ॐ अथ नवग्रहसूक्तम्। ममोपात्तसमस्तदुरितक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थम् आदित्यादिनवग्रहदेवताप्रसादसिद्ध्यर्थम् आदित्यादिनवग्रहनमस्कारान् करिष्ये। ॐ आसत्येन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यञ्च हिरण्ययेन सविता रथेना देवो याति भुवना विपश्यन् अग्निं दूतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुं येषामीशे पशुपतिः पशूनां चतुष्पदामुत च द्विपदाम् निष्क्रीतोऽयं यज्ञियं भागमेतुरायस्पोषाय जमानस्य सन्तु। ॐ अधिदेवता प्रत्यधिदेवता सहिताय आदित्याय नमः। ॐ आप्यायस्व समेतु ते विश्वतः सोमवृष्णियं भवावाजस्य संगथे अप्सु मे सोमो अब्रवीदन्तर्विश्वानि भेषजा अग्निञ्च विश्वशम्भुवमापश्च विश्वभेषजीः गौरीमिमाय सलिलानि तक्षत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषी सहस्रा अक्षरा परमेऽप्योमन्। ॐ अधिदेवता प्रत्यधिदेवता सहिताय सोमाय नमः। ॐ अग्निर्मूर्धा दिवः ककुत्पतिः पृथिव्या अयम् अपागुं रेतागुं सिजिन्वति त्योना पृथिवी भवान् रक्षदा निवेशनी यच्छानः शर्म सप्रथाः क्षेत्रस्य पतिना वयगुं हितेनेव जयामसि गामश्वं पोषयित्वासनो मृडातीदृशे। ॐ अधिदेवता प्रत्यधिदेवता सहिताय अंगारकाय नमः। ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुं सृजेथामयञ्च पुनः कृण्वग्स्त्वा पितरं युवानमन्वातागुं सेत्वयितन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमस्य पागुं सुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोश्नप्त्रे स्थो विष्णोस्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा। ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः। ॐ बृहस्पते अतियदर्यो अर्हा आद्विमद्विभाति क्रतुमज्जनेषु यद्दीदयच्छवसर्तप्रजात तदस्मासु द्रविणन्धेहि चित्रम् इन्द्रमरुत्वह्य पाहि सोमं यथाशार्याते अपि वस्सु तस्य तव प्रणीति तव शूरशर्मन्ना विवासन्ति कवयस्सु यज्ञाः ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुचो वेन आवह स बुद्ध्या उपमा अस्य विष्ठा सतश्च योनिमसतश्च विवह। ॐ अधिदेवता प्रत्यधिदेवता सहिताय बृहस्पतये नमः। ॐ प्रवशुक्राय भानवे भरध्वं हव्यं मतिञ्चाग्नये सुपूतं यो दैव्यानि मानुषा जनुगुंषि अन्तर्विश्वानि विद्मना जिगाति इन्द्राणि मासु नारिषु सुपत्नीमहमश्रवं नह्यस्या अपरञ्चन जरसामरते पतिः इन्द्रं वो विश्वतस्परिहवामहे जनेभ्यः अस्माकमस्तु केवलः। ॐ अधिदेवता प्रत्यधिदेवता सहिताय शुक्राय नमः। ॐ शन्नो देवीरभिष्टय आपो भवन्तु पीतये शंयोरभिस्रवन्तु नः प्रजापतेन त्वदेतान्यन्यो विश्वा जातानि परिता बभूव यत्कामास्ते जुहुमस्तन्नो अस्तु वयग्स्याम पतयोरयीणाम् इमञ्यमप्रस्तरमाहि सीदाङ्गिरोभिः पितृभिः संविदानः आत्वा मन्त्राः कविशस्तावहन्त्वेनाराजन् हविषामादयस्व। ॐ अधिदेवता प्रत्यधिदेवता सहिताय शनैश्चराय नमः। ॐ कयानश्चित्र आभुवदूती सदा वृधः सखा कया शचिष्ठया वृता आयङ्गोः प्रश्निरक्रमीदसनन्मातरं पुनः पितरं च प्रयन्सुवः
यत्ते देवी निरृतिराबबन्धदामग्रीवा स्वविचर्त्यम् इदन्ते तद्विष्याम्यायुषो न मध्यादथा जीवः पितुमद्भिः प्रमुक्तः। ॐ अधिदेवता प्रत्यधिदेवता सहिताय राहवे नमः। ॐ केतुं कृण्वन्न केतवे पेशो मर्या अपेशसे समुषद्भिरजायथाः। ब्रह्मा देवानां पदवीः कवीनां ऋषिर्विप्राणां महिषो मृगाणां श्येनो गृध्राणगस्वधितिर्वनानागुं सोमः पवित्रमत्येतिरेभन् सचित्रचित्रं चितयन्तमस्मे चित्रक्षत्रचित्रतमं वयोधाम् चन्द्रं रयिं पुरुवीरं बृहन्तं चन्द्रचन्द्राभिर्गृणते युवस्व। ॐ अधिदेवता प्रत्यधिदेवता सहितेभ्यः केतुभ्यो नमः। ॐ आदित्यादिनवग्रहदेवताभ्यो नमो नमः। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।